श्री विठ्ठल विंशतिः कविताजितकल्लोलिकन्यका कान्तवक्षसे करुणादिगुणाढ्याय कमलानिधये नमः। इष्टका भगवती सरस्वती साम्प्रतं भवतु सानने मम। इष्टकाश्रयशुभस्व विग्रहम् विठ्ठलं विमलमीरितुं यते। इष्टकापदि परस्वयं पुमान् चन्द्रभाग भवदश्वरकन्धरः। इष्टकापदिह पण्डरीपुरे साम्प्रतं जयति चन्द्रभागया। श्रीविठ्ठलं नीलसरोजकान्तिम् श्रीचन्द्रभागादवलोकयन्ती। अत्रैव नित्यं स्थितिमादधाना श्रीचन्द्रभागेति नदी बभूव। श्रीचन्द्रमध्यस्थितमत्र कृष्णम् सक्तं पृथिव्यामवलोक्य युक्तम्। श्रीचन्द्रभासा समुपागतात्र श्रीचन्द्रभागेति नदी बभूव। भीमात्मनो यातु गणस्य हन्ता भीमाग्रजातेन नुतोय आसीत्। भीमानुजातस्य रथस्य यन्ता भीमातटे सम्प्रति राजते सः। भीष्मस्य माता सरिदेव सोऽयम् भीमा भवव्याजदवानलस्य। भीमानुजप्रेयसि जातकामा भीमाभिधाना वहतीह रम्या। इष्टका चन्द्रभा चन्द्रमा विठ्ठलश्चन्द्रभागा ततस्तत्पदालम्बिनी। चन्द्रभागाभिदा सर्वदा सन्निधिं संविधायात्र सा सत्सरित्क्रीडति। पुण्डरीकवदहो नयनन्ते पुण्डरीकनयनं तदुशन्ति। पुण्डरीकसुजने नयनन्ते पुण्डरीकनयनोऽसि वस्तुतः। तपसां तत्परमुत्तमं तपः पितुराराधनमित्यवैम्यहम्। पितृशुश्रूषुवरस्य दर्शने स भवानिष्टकया तपस्यति। उद्गता विनिहिता पदाम्बुजे तावके जयति देवकीसुत। इष्टकानि ददती नतात्मनाम् पुण्डरीककरसङ्गकोमला। नाम्बुजे न मुनिनाथ मानसे नापि नन्दभवने न मातरी। तिष्ठतीह यदि हेष्टकातले पुण्डरीककलिते कृतादरः। इष्टका रुक्मिणी पण्डरी नायकः श्रीपदाम्भोजसन्धारिणी सागता। इष्टका रूपिणी राजते निश्चितं यां समास्थापय श्रीयुतो भासते। इष्टका स्थापराः काठके पाठिता आनयन् सश्रमो मानवो नो भवेत्। इष्टकां मत्पदैकाश्रयां पूजयन्निष्टकामाप्तिमानस्तु भूभूषणम्। इत्यसौ विठ्ठलः श्रीदया चोदितः पण्डरीपत्तने पुण्डरीकार्चितः। इष्टकां काञ्चनः श्रीमतीमाश्रितश्चन्द्रभागान्तिके चारु संशोभते। इष्टकाननमुशन्ति राघवम् त्वाममी बुधवराः पितुर्गिरा। इष्टकापदमिहाथ यादवम् पूजकस्य महतः पितुर्गिरम्। इष्टकापथ जनानुषङ्गतः पापमागतमपोहितुम् परम्। इष्टकापदमिहानतः प्रभुम् विठ्ठलं भज विमोक्ष्यसे ततः। इष्टका जगति सर्वतो जनाः कष्टकालवशगादधत्यघम्।
इष्टकापदममुं विनम्यते स्पष्टका भुवि भवन्तु शोभनाः राधावक्रानन्तवाग्विभ्रमाढ्यम् वश्यम् कृत्वा स्वै रसैर्मार्गमध्ये रोधो वक्रा चन्द्रभागा स्वभूमा कृष्णाश्लिष्टा गाहते सौरसान्तः चन्द्रम् त्वम् मनसा सृजः किल पुरा तस्याथ भाविठ्ठल सा चाग्रे सुभगा पगा प्रवहति श्रीचन्द्रभागाभिधा पापस्थाक्षरमप्यहो न सहते पुण्यस्वरूपायतः तस्मात्पेन विना जनैः समुदिता श्रीचन्द्रभागेति सा अष्टदिक्षुश्रुता दष्टनारीश्वरा दष्टभूतिप्रदा दष्टमी सम्भवात् अष्टमूर्त्यानता दष्टवर्णेडिता दिष्टकावस्थिता दिष्टमन्यन्न मे पण्ढर्पूरिति नामधेयमहिते दिव्यस्थले क्रीडतः वैदर्भीसहितस्य यादवमणेः सौम्येष्टकावर्तिनः कन्दर्पस्य पितुस्तवोऽयमुदितः श्रीनिधेर्वाङ्निधेः वैदर्भीषुभरीतिमान् विजयते सर्वेष्टकामप्रदः।